कः अस्ति अत्र? कः अस्ति अत्र? आमां महोदय, वदतु वदतु। किं किम् अस्ति खादितुं? दोसा अस्ति, इड्ली अस्ति, चाय अस्ति, वडा अस्ति, पूरी भाजी अस्ति, पाव भाजी अस्ति। दोसा दोसा ददातु। दोसा अस्ति, चटनी नास्ति। चटनी नास्ति। इड्ली इड्ली ददातु। इड्ली अस्ति, सांबर नास्ति। पूरी भाजी पूरी अस्ति, भाजी नास्ति। चायं ददातु। चाय अस्ति, शर्करा नास्ति। किंचित् जलं वा ददातु। महोदय, जले अस्ति, किन्तु चषका नास्ति। मूर्ख, आपणं कीलयतु। ताल अस्ति, कुञ्चिका नास्ति। चलतु रमेश, गच्छावः। स्वामी, 10 रूप्यकाणि। किमर्थम्? अत्र अर्धघण्टा उपविष्टवान्, 10 रूप्यकाणि ददातु। धनस्यूतम्